नमस्ते प्रिय प्रेक्षकाः। अत्र वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्रतः 40तम श्लोकः अहमत्र पठामि। नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महदो भयात्। अथ श्लोकस्य पदच्छेदः। न इह अभिक्रमनाशः अस्ति प्रत्यवायः न विद्यते स्वल्पम् अपि अस्य धर्मस्य त्रायते महदः भयात्। अथ श्लोकस्य अन्वयः। इह अभिक्रमनाशः न अस्ति प्रत्यवायः न विद्यते अस्य धर्मस्य स्वल्पमपि महदः भयात् त्रायते। अथ श्लोकस्य अस्य सारांशः। भो अर्जुन, मोक्षमार्गमये अस्मिन् कर्मयोगे तस्य अनुष्ठानं कुर्वतां जनानां भय आशङ्कायाः आवश्यकता नास्ति। यदि कर्म न पूर्णं तथापि निष्फलं न भवति च। अल्पस्य कर्मणः अपि महत् फलं लभेत। तद् फलं च सद्वासनाय प्रेरयति नेष्यति च। धन्यवादः।